राम राम नमः सर्वेभ्यः स्वागतं टू क्लास 5 ऑफ भागवत भाव। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदन्तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। संहिता, you can revise the first few verses. कुन्त्युवाच नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितम् मायाजवनिकाच्छन्नमज्ञाधोक्षजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानां मुनीनाममलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। Good. So we have finished till there now. So the first verse today, next verse, we will begin. Mahati, you can repeat after me. Samhita, you can take this verse. Next verse, Mahati, you can repeat. Yatha Hrishikesh. यथा हृषीकेश यथा हृषीकेश खलेन देवकी खलेन देवकी खलेन देवकी कंसेन रुद्धा कंसेन रुद्धा कंसेन रुद्धा अतिचिरम् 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 शुचार्पिता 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 विमोचिताहम् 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 च सहात्मजा विभो च सहात्मजा विभो च सहात्मजा विभो त्वयैव नाथेन त्वयैव नाथेन त्वयैव नाथेन मुहुर्विपद्गणात् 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 यथा हृषीकेश यथा हृषीकेश यथा हृषीकेश खलेन देवकी खलेन देवकी खलेन देवकी कंसेन रुद्धा कंसेन रुद्धा कंसेन रुद्धा अतिचिरं शुचार्पिता अतिचिरं शुचार्पिता
अतिचिरं शुचार्पिता विमोचिताहञ्च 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 सहात्मजा विभो सहात्मजा विभो सहात्मजा विभो त्वयैव नाथेन त्वयैव नाथेन त्वयैव नाथेन मुहुर्विपद्गणात् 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 यथा हृषीकेश यथा हृषीकेश यथा हृषीकेश खलेन देवकी खलेन देवकी खलेन देवकी यथा हृषीकेश खलेन देवकी यथा हृषीकेश खलेन देवकी यथा हृषीकेश खलेन देवकी कंसेन रुद्धातिचिरम् कंसेन रुद्धाति चिरं कंसेन रुद्धाति चिरं शुचार्पिता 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 कंसेन रुद्धातिचिरं शुचार्पिता कंसेन रुद्धाति चिरं शुचार्पिता कंसेन रुद्धाति चिरं शुचार्पिता विमोचिताहञ्च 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 सहात्मजा विभो सहात्मजा विभो सहात्मजा विभो विमोचिताहञ्च सहात्मजा विभो विमोचिताहञ्च सहात्मजा विभो विमोचिताहञ्च सहात्मजा विभो त्वयैव नाथेन त्वयैव नाथेन त्वयैव नाथेन मुहुर्विपद्गणात् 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 त्वयैव नाथेन मुहुर्विपद्गणात् त्वयैव नाथेन मुहुर्विपद्गणात् त्वयैव नाथेन मुहुर्विपद्गणात् Whole shloka twice. यथा हृषीकेश खलेन देवकी कंसेन रुद्धाति चिरं शुचार्पिता विमोचिताहञ्च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् यथा हृषीकेश खलेन देवकी कंसेन रुद्धाति चिरं शुचार्पिता विमोचिताहञ्च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् Good. Next verse 24 Mahati. विशान्महाग्नेः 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 पुरुषाद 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 दर्शनात् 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 असत्सभायाः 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 वनवास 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 कृच्छ्रतः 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 मृधे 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 अनेक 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 महारथास्त्रतः
महारथास्त्रतः द्रौण्यस्त्रतः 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 चास्म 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 हरेभिरक्षिताः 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 विषान्महाग्नेः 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 पुरुषाददर्शनात् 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 असत्सभायाः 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 वनवासकृच्छ्रतः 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 मृधे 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 अनेकमहारथास्त्रतः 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 द्रौण्यस्त्रतश्च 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 अस्महरेभिरक्षिताः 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 विषान्महाग्नेः पुरुषाददर्शनात् विषान्महाग्नेः पुरुषाददर्शनात् विषान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः असत्सभाया वनवासकृच्छ्रतः असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतः मृधे मृधेनेकमहारथास्त्रतः मृधे मृधेनेकमहारथास्त्रतः द्रौण्यस्त्रतश्चास्महरेभिरक्षिताः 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 Whole shloka twice. विषान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतः द्रौण्यस्त्रतश्चास्महरेभिरक्षिताः विषान्महाग्ने पुरुषाददर्शनात् Repeat. Vishan विषान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतः द्रौण्यस्त्रतश्चास्महरेभिरक्षिताः Mahati, repeat the next verse also. विपदः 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 सन्तु नः सन्तु नः सन्तु नः शश्वत् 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 तत्र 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 जगद्गुरो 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 भवतः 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 दर्शनं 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 यत् स्यात् यत् स्यात् यत् स्यात् अपुनर्भव अपुनर्भव
अपुनर्भव दर्शनं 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 विपदः सन्तु विपदः सन्तु विपदः सन्तु नश्यश्वत् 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 तत्र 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 जगद्गुरो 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 भवतो दर्शनं भवतो दर्शनं भवतो दर्शनं यत् स्यात् यत् स्यात् यत् स्यात् अपुनः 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 भवदर्शनं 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 विपदः सन्तु नश्यश्वत् विपदः सन्तु नश्यश्वत् विपदः सन्तु नश्यश्वत् तत्र तत्र जगद्गुरो तत्र तत्र जगद्गुरो तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् भवतो दर्शनय्य स्यात् भवतो दर्शनय्य स्यात् अपुनर्भवदर्शनम् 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 the whole thing twice. विपदः सन्तु नश्यश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनय्य स्यात् अपुनर्भवदर्शनम् विपदः सन्तु नश्यश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनय्य स्यात् अपुनर्भवदर्शनम् Next verse. Arjun, you can repeat. जन्मैश्वर्य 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 श्रुतश्रीभिः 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 एधमान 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 मदः पुमान् मदः पुमान् मदः पुमान् नैवार्हति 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 अभिधातुं वै अभिधातुं वै अभिधातुं वै त्वां त्वां त्वाम् अकिञ्चन गोचरम् अकिञ्चन गोचरम् अकिञ्चन गोचरम् जन्मैश्वर्य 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 श्रुतश्रीभिः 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 जन्मैश्वर्य श्रुतश्रीभिः जन्मैश्वर्य श्रुतश्रीभिः जन्मैश्वर्य श्रुतश्रीभिः एधमानमदः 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 पुमान् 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 एधमानमदः पुमान् एधमानमदः पुमान् एधमानमदः पुमान् नैवार्हति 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 अभिधातुं वै अभिधातुं वै अभिधातुं वै नैवार्हत्यभिधातुं वै नैवार्हत्यभिधातुं वै नैवार्हत्यभिधातुं वै त्वामकिञ्चन त्वामकिञ्चन
त्वामकिञ्चन गोचरं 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 त्वामकिञ्चन गोचरम् त्वामकिञ्चन गोचरं त्वामकिञ्चन गोचरम् Whole shloka twice. जन्मैश्वर्यश्रुतश्री जन्मैश्वर्यश्रुत श्रीभिरे I will tell the whole oh, first line together also. Then you sure. get. जन्मैश्वर्यश्रुतश्रीभिरेधमानमदः पुमान् जन्मैश्वर्यश्रुतश्रीभिरेधमानमदः पुमान् जन्मैश्वर्यश्रुतश्रीभिरेधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् The whole verse. जन्मैश्वर्यश्रुतश्रीभिरेधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् जन्मैश्वर्यश्रुतश्रीभिरेधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् Next verse. You only repeat. Arjun, continue. Namaha नमः नमः अकिञ्चन वित्ताय अकिञ्चन वित्ताय अकिञ्चन वित्ताय निवृत्त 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 गुणवृत्तये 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 आत्मारामाय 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 शान्ताय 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 कैवल्यपतये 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 नमः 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 नमो किञ्चन नमो किञ्चन नमो किञ्चन वित्ताय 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 नमो किञ्चन वित्ताय नमो किञ्चन वित्ताय नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये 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 आत्मारामाय शान्ताय आत्मारामाय शान्ताय आत्मारामाय शान्ताय कैवल्यपतये नमः कैवल्यपतये नमः कैवल्यपतये नमः नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये नमो किञ्चन नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मारामाय शान्ताय कैवल्यपतये नमः आत्मारामाय शान्ताय कैवल्यपतये नमः आत्मारामाय शान्ताय कैवल्यपतये नमः Whole shloka, repeat. नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मारामाय शान्ताय कैवल्यपतये नमः नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये
आत्मा रामाय शान्ताय कैवल्यपतये नमः. Good.